देव्यापराधक्षमापणस्तोत्रं न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथाः न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातः त्वदनुसरणं क्लेशहरणम् विधेरज्ञ्रविणविरहेणा लसतया विधेयासख्यत्वात् तव चरणयोर्याच्युतिरभूत् तदेतत्क्षन्तव्यं जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरलाः परं तेषां मध्ये विरलतरलोऽहं तव सुतः मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातः तव चरणसेवा न रचिता न वा दत्तं देवि द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरुपमं यत्प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्तादेव विविधविधिसेवा कुलतया मया पञ्चाशीतेरधिकमपलीते तु वयसि इदानीं चेन्मातः तव यदि कृपा नापि भवता नीरालं बोलंबो दरजननी कम्यामि शरणम जलपाको भवति मधुपाको पमगिरः निरातम कोरम को निहरति चिरम कोटि कनकैह तवा परणे करने विषति मनुवर्णे फलमिदम् जनको जानीते जननि जपनीयं जपविधौ चिताभस्मालेपो गरलमशनं दिक्पटधरो जटाधारी कण्ठे भुजगपतिहारे पशुपतिः भूतेशो। भजति जगदीशैकपदवीं भवानि त्वत्पाणिग्रहण परिपाटीफलमिदं न मोक्षस्याकाङ्क्षा भवविभववाञ्चापि च न मे न विज्ञानापेक्षा शशिमुखि न पुनः संयाचे जननि जननं यातु मम वै मृडानि रुद्राणि शिव शिव भवानीति जपतः नाराधितासि विधिना विविधोपचारैः किं रूक्षचिन्तनपरैः न कृतं वचोभिः श्यामे त्वमेव यदि किञ्चन मय्यनाथे दत्स्ये कृपामुचितमम्ब परं तवैव मग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवे शिवे न तच्छटत्वं मम भावयेताः क्षुधा तृषार्ता जननीं स्मरन्ति जगदम्बविचित्रमत्र किम् परिपूर्णा करुणास्ति चेन्मयी अपराधपरम्परावृतं न हि माता समुपेक्षते सुतं मत्स्यमः पातके नास्ति पापग्नि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु इति श्री आदिशङ्कराचार्यविरचिता देव्यापराधक्षमापणस्तोत्रं सम्पूर्णम्